हरिः ओं गणपतये नमः। अथ श्री आनन्दलहरी भवानी स्तोतुं त्वां प्रभवति चतुर्भिर्नवदनैः प्रजानामीशान त्रिपुरमथनः पञ्चभिरपि न खड्भिः सेनानीर्दशशतमुखैरप्यहिपति तदान्येषां केषां कथमस्मिन्नवसरः घृतक्षीरद्राक्षा मधुमधुरिमाकैरपि पदैर्विशेष्यानाख्येयो भवति रसनामात्रविषयाः तथा ते सौन्दर्यं परमशिवतृङ्गमात्रविषयाः कथङ्कारं ब्रूमः सकलनिगमागोचरगुण्ये सकलनिगमागोचरगुण्ये मुखे ते ताम्बूलं नयनयुगले काजलकला ललाटे काश्मीरम् विलसति गले माक्तिकलता स्फुरत्काञ्ची साटी प्रेतुकटितटे हाटकमयि भजामि त्वां गौरी नगपतिकिशोरीमविरतम् नगपतिकिशोरीमविरतम् विराजन्मन्दार द्रुमकुसुमहारस्तनतटी नदाद्वीणानाद श्रवणविलसत्कुण्डलगुणा नताङ्गी मातङ्गी रुचिरगतिभङ्गे भगवती सती सम्भोरम्भोरु अचटुलचक्षुरविजयते अचटुलचक्षुरविजयते नवीनार्कभ्राजन् मणिकनकभूषा परिकरैर्व्रताङ्गी सारङ्गी रुचिरनयनाङ्गे कृतशिवा तडेतीतापीताम्बरललितमञ्जीरशोभगा ममापर्णपूर्णा निरवधिसुखैरस्तु सुमुखी हिमाद्रेः सम्भूता सुललितकरैः पल्लवयुता सुपोस्तामुक्ताभिर्भ्रमरकलिताचालकभरैः
कृतस्थाणुस्थान कुच फल नतासुप्ति सरसा रुजामन्त्रे गन्त्रे विलसति चिदानन्दलतिका विलसति चिदानन्दलतिका सपर्णामाकीर्णा कतिपयगुणैः सादरणीयः श्रयन्त्यान्ये वल्ली मम तु मतिरेवं विलसति अपर्णे का सेव्या जगति सकलैर्यत्परिव्रताः पुराणोऽपि स्थाणुः पालति किल कैवल्यपदवीं पालति किल कैवल्यपदवीं विधात्रे धर्माणा त्वमसि सकलाम्नाय जननी त्वमर्थानां मूलम् धन धन मनीयाङ्घ्रिकमले त्वमादिः कामानां जननी कृतकन्दर्पविधये सतां मोक्षैर्वीजम् त्वमसि परमब्रह्ममहिषी त्वमसि परमब्रह्ममहिषी प्रभूता भक्तिस्ते यदपि न ममालोलमनस त्वया तु श्रीमाद्या सदयमवलोक्योऽहमधुना पयोदापानीया दिशति मधुरं चातकमुखे प्रशंसख्ये कैर्वा विधिभिरनुनीता मम मतिः कृपापाङ्गालोकम् वितरतरसा साधुचरिते न ते योगोपेक्षा मयि शरणदीक्षामुपगते न चेद्येष्टां दद्या दनुपदमहुकल्पलतिका विशेषः सामान्यः कथमितरवल्ली परिकरे कथमितरवल्ली परिकरे महान्तं विश्वासम् तव चरणपङ्केरुहयुगे निधायान्यन्नैव श्रेतमिह मया दैवतमुनि तथापि त्वच्चेतो यदि मयि न जायेत सदयम् निरालम्बुदरजननिकं यामि शरणम् दरजननिकं यामि शरणम् अयः स्परसे लगनम् सपदि लभते हेमपदवीम् यथा रात्यापाथः
शुचि भवति गङ्गोगमिलितम् तथा तापैरतिमलिनमन्तरमम यदि त्वयि प्रेम्णासक्तम् कथमिव न जायेत विमलम् कथमिव न जायेत विमलम् त्वदन्यास्मादीक्षा विषयफललाभेन नियमः स्वमर्थानमीक्षा धिकमपि समरथा वितरणे इति प्राहुः प्राञ्चः कमलभवनाद्यास्त्वयि मनः त्वदासक्तं नक्तं दिवमुचितमीशानि कुरु तत् दिवमुचितमीशानि कुरु तत् स्फुरन्नानारत् स्फटिकमयभित्ते प्रतिफल त्वादाकारं चञ्च सधरकलासोदशिखरम् मुकुन्द ब्रह्मेन्द्र प्रवृत्ति परिवारं विजयते तवागारं रम्यं त्रिभुवनमहाराजगृहिणी त्रिभुवनमहाराजगृहिणी निवासः कैलासे विदिशतमखाद्याः स्तुतिकारः कुटुम्बं त्रैलोक्यं व्रतकरपुटाः सिद्धिनिकराः महेशाः प्राणेशास्तदवनिधरादिशतनये न ते सौभाग्यस्य क्वचिदपि मनागस्तितुलना क्वचिदपि मनागस्तितुलना वृको वृद्धोयानं विषमसन्मासानिवसनम् श्मशानं क्रीडा भोर्भुजगनिव भूषणविधिः समग्रा सामग्री जगति विदितेवं स्मरति यदेतस्यैश्वर्यम् तव जननि सौभाग्यमहिमा तव जननि सौभाग्यमहिमा अशेष ब्रह्माण्ड प्रलय विधि नैसर्गिकमतिः श्मशाने श्वासिनः कृतभसितले पापसुपतिः दधौ कण्ठे हाला अलमखिलभूगोलकृपया भवात्याः सङ्गात्याः फलमिति च कल्याणी कलये फलमिति च कल्याणी कलये तदीयं सौन्दर्यं निरतिशयमालोक्य परया भियैवासीत् गङ्गा जलमयतनुः शैलतनये
तदेतस्यास्तस्मात् वदनकमलं वीक्ष्य कृपया प्रतिष्ठामातन्वा निजशिरसिवासेन गिरिशा विशालश्रीखण्ड द्रवमृगमदाकीर्णभूषणा प्रसूनव्यामिश्रं भगवति तवाभ्यङ्गसलिलम् समादाय स्राश्च चलितपदपांसो निजकरैः समाधाप्य सृष्टिं विबुधपुरपङ्केरुहदृशां विबुधपुरपङ्केरुहदृशाम् वसन्ते सानन्दे कुसुमितलताभिः परिवृते स्फुरन्नानापान्ये सरसिकलहंसालि सुभगे सखीभिः खेलन्तीं मलय पवनान्दोलिततले स्मरेद्यास्मां तस्य ज्वरजनितपीडापसरति अथ श्रीषट्कामः श्रीमच्छङ्कराचार्य विरचिता आनन्दलहरी।